ओम नमो भगवते वासुदेवाय। अथ चतुर्थोऽध्यायः। उद्धव उवाच, अथ ते तदनुज्ञाता भुक्त्वा पीत्वा च वारुणीं तया विभ्रंशितज्ञाना दुरुक्तैर्मर्मपस्पृशुः तेषां मैरेयदोषेण विषमीकृतचेतसां निम्लोचति रवावासीद् वेणूनामिव मर्दनम्। भगवान् स्वात्ममायाया गतिं तामवलोक्य सः सरस्वतीमुपस्पृश्य वृक्षमूलमुपाविशत्। अहं चोक्तो भगवता प्रपन्नार्तिहरेणः बदरीं त्वं प्रयाहीति सुकुलं सञ्जिहीर्षुणा। अथापि तदभिप्रयतं जानन्नहमरिन्दम। पृष्ठतोऽन्वगमं भर्तुः पादविश्लेषणाक्षमः अद्राक्षमेकमासीनं विचिन्वन् दयितं पतिं श्रीनिकेतं सरस्वत्यां कृतकेतमकेतनं श्यामावदातं विरजं प्रशान्तारुणलोचनं दोर्भिश्चतुर्भिर्विदितं पीतकौशाम्बरेण च वाम ऊरावधिश्रित्य दक्षिणाङ्घ्रिसरोरुहम् अपाश्रितार्भगाश्वत्थम् अकृशं त्यक्तपिप्पलम्। तस्मिन् महाभागवतो द्वैपायन सुहृत्सखा लोगाननुचरन् सिद्ध आससादयदृच्छया। तस्यानुरक्तस्य मुनेर्मुकुन्दः प्रमोदभावानतकन्धरस्य आशृण्वतो मामनुरागहाससमीक्षया। विश्रमयन्नुवाच श्रीभगवानुवाच, वेदाहमन्तर्मनसीप्सितं ते ददामि यत्तद्दुरवापमन्यैः। सत्रे पुरा विश्वसृजां वसूनां मत्सिद्धिकामेन वसोत्वयेष्टः। स एष साधोचरमो भवानाम् आसादिदस्ते मदनुग्रहो यत् यन्मां नृलोकान्रह उत्सृजन्तं दिष्ट्या ददृश्वान् विशदानुवृत्तिया। पुरा मया प्रोक्तमजाय नाभ्ये पद्मे निषण्णाय ममादिसर्गे ज्ञानं परं मन्महिमावभासं यत्सूरयो भागवतं वदन्ति। इत्यादृतोक्तः परमस्य पुंसः प्रतिक्षणानुग्रहभाजनोऽहं स्नेहोत्थरो मास्खलिताक्षरस्थं मुञ्जन् शुचः प्राञ्जलिराबभाषे। कोऽन्वीषते पादसरोजभाजां सुदुर्लभोऽर्थेषु चतुर्ष्वपीह। तथापि नाहं प्रवृणोमि भूमन् भवत्पदाम्भोजनिषेवणोत्सुकः। कर्माण्यनीहस्य भवो भवस्यते दुर्गाश्रयोथारिभयात्पलायनम्। कालात्मनो यत् प्रमदायुताश्रयः स्वात्मन्यतेः खिद्यति धेर्विदामिह। मन्त्रेषु मां वा उपहूय यत्त्वम् अकुण्ठिताखण्डसदात्मबोधः। पृच्छेः प्रभो मुग्ध इवाप्रमत्तः तन्नो मनो मोहयतीव देव। ज्ञानं परं स्वात्मरः प्रकाशं प्रोवाच कस्मै भगवान् समग्रम्। अपिक्षमन्नो ग्रहणाय भर्तर्वदाञ्जसा यद्वृजिनं तरेम। इत्यावेदितहार्दाय मह्यं स भगवान् परः आदिदेशारविन्दाक्षात्मनः परमां स्थितिम्। स एवमाराधितपादतीर्थात् अधीततत्त्वात्मविबोधमार्गः प्रणम्य पादौ परिवृत्य देवम् इहागतोऽहं विरहातुरात्मा। सोऽहं तद्दर्शनाह्लादवियोगार्तियुतः प्रभोः गमिष्ये दयितं तस्य बदर्याश्रममण्डलम्। यत्र नारायणो देवो नरश्च भगवान् ऋषिः मृदु तीव्रं तपो दीर्घं ते पाते लोकभावनौ। श्रीशुक उवाच इत्युद्धवादुपाकर्ण्य सुहृदां दुःसहं वधं ज्ञानेनाशमयत् क्षत्ता शोकमुत्पतितं बुध। सतं महाभागवतं व्रजन्तं कौरवर्षभ विश्रम्भादभ्यधत्तेदं मुख्यं कृष्णपरिग्रहे। विदुर उवाच ज्ञानं परं स्वात्मरः प्रकाशं यदाह योगेश्वर ईश्वरस्ते वक्तुं भवान्नोऽर्हति यद्धि विष्णोः भृत्या स्वभृत्यार्थकृतश्चरन्ति। उद्धव उवाच ननु ते तत्त्वसम्राध्यर्षिः कौशारवोऽन्ति मे साक्षाद् भगवतादिष्टोमर्त्यलोकं जिहासता। श्रीशुक उवाच
इति सह विदुरेण विश्वमूर्तेः गुणकथया सुधया प्लावितोरुतापः क्षणमिव पुलिने यमस्वसुस्तां समुषित औबगविर्निशां ततोगात् राजोवाच निधनमुपगदेषु वृष्णिभोजेषु अधिरथयूथपयूथपेषु मुख्य स तु कथमवशिष्ट उद्धवो यत् हरिरपि तत्यज आकृतिं त्रधीश श्रीशुक उवाच ब्रह्मशापापदेशेन कालेनामोघवाञ्छित संहृत्य सुकुलं नूनं त्यक्ष्यन् देहमचिन्तयत् अस्माल्लोकादुपरते मयि ज्ञानं मदाश्रयम् अर्हत्युद्धव एवाद्धा सम्प्रत्यात्मवतां वर नोद्धवोऽन्वभिमन्यूनो यद्गुणैर्नार्दितः प्रभुः अतो मद्वैनं लोकं ग्राहयन्निव तिष्ठतु एवं त्रिलोकगुरुणा सन्दिष्टशब्दयोनिना बदर्याश्रममासाद्य हरिमीजे समाधिना विदुरोऽप्युद्धवाच्छ्रुत्वा कृष्णस्य परमात्मनः क्रीडयोपात्तदेहस्य कर्माणि श्लाघितानि च देहन्यासं च तस्यैवं धीराणां धैर्यवर्धनम् अन्येषां दुष्करतरं पशूनां विक्लवात्मनाम् आत्मानं च कुरु श्रेष्ठ कृष्णेन मनसेक्षितं ध्यायन् गते भागवते रुरोद प्रेमविह्वलः कालिन्द्याः कदिभिः सिद्धा अहोभिर्भरदर्षभः प्रापद्यत स्वसरितं यत्र मित्रासुतो मुनिः श्रीहरये नमः इति श्रीमद्भागवते महापुराणे तृतीयस्कन्धे विदुरोद्धवसंवादे चतुर्थोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।